स्वासानन्दं शिवं ब्रह्मणामेशस्फुरुदयशधीः बालानां सुखबोधाय परिवर्तनं शेखरम् इदानीं प्रथमम् अस्माभिः एकः नियमः कल्पितः प्रत्ययग्रहणे प्रत्ययस्य यत्र यत्र पाणिनिः प्रत्ययं गृह्णाति तत्र सर्वत्र अस्माभिः न केवलं सः प्रत्ययः ग्राह्यः तस्य प्रत्ययस्य प्रकृतिं तं प्रत्ययम् इति मिलित्वा ग्राह्यम् इति उक्तम् परन्तु सर्वत्र तथा कर्तुं न शक्यते इति तस्याः परिभाषायाः अपवादपरिभाषाः अस्माभिः पठिताः अवतप्ते नकुलस्थितम् इति एकम् उदाहरणम् अस्माभिः दत्तं तत्र क्षेपे इति सूत्रं विद्यते इदानीं सप्तम्यन्तं पदं किं विद्यते अवतप्ते इति विद्यते सप्तम्यन्तं पदं तान्तेन सह समासं प्राप्नोति इत्यर्थः सूत्रस्य संख्या का क्षेपे इति सूत्रस्य द्वितीयाध्यायस्य प्रथमपादस्य 47तमं सूत्रम् द्वितीयाध्यायस्य प्रथमपादस्य विद्यते क्षेपे क्षेपः निन्दा क्षेपे गम्यमाने सप्तम्यन्तं पदम् इक्तान्तेन इक्त इति प्रत्ययान्तेन सह समस्यते तत्पुरुषस्य समासः भवति अवतप्ते नकुलस्थितं तवैतत् अन्यथा अहं किञ्चित् वदामि प्रवाहे मूत्रितं भस्मनि हुतम् एतत् स्वीकरोमि इदानीं प्रवाहे मूत्रितं त्वया किमपि मया किञ्चित् दत्तं किल मया किञ्चित् कानिचन रूप्यकाणि तुभ्यं दत्तानि तानि कथं त्वया सम्यक् स्वीकृतानि वा तानि सम्यक् व्ययीकृतानि वा बहु उपकाराय आसीद्वा इति अहं पृच्छामि सार् किं सार् केवलम् एकमेव रूप्यकं भवता दत्तं तत् किमर्थं तेन किं वा कर्तुम् अहं शक्नोमि एकं रूप्यकं दत्वा बहुवारं पृच्छन्ति भवन्तः पुनः पुनः अयं पृच्छति मया एकं रूप्यकं दत्तं किल तत् सम्यक् व्ययीकृतं वा तदनन्तरम् अतीव कोपः आगतः रामानुजस्य सः वदति सार् प्रवाहे मूत्रितं सार् तत् इत्युक्ते प्रवाहः नदी प्रवाहे अयं स्नानं करोति तदानीं मूत्रम् आगतम् इदानीं तावत् मूत्रविसर्जनं कृतवान् तच्च मूत्रं कुत्र अस्ति इति द्रष्टुं शक्यते वा प्रवाहः इत्युक्ते महदस्ति जलं तत्र इदमपि जलं मूत्रमपि जलमेव परन्तु तस्मिन् जले एतत् कुत्र अस्ति इति द्रष्टुं शक्यते वा तद्वत् मम तावत् महान् व्ययः मया तावत् 1,00,000 रूप्यकाणि व्ययीकृतानि भवता एकं रूप्यकं दत्ता मया दत्तं कथम् अस्ति किं कृतवान् इत्युक्ते तत्सर्वं प्रायः प्रवाहे मूत्रितमिव इत्युक्ते क्षेपः अयं तावत् निन्दति कं निन्दति आचार्यं भवता यत् दत्तं एकं रूप्यकं तत् प्रवाहे मूत्रितम् इत्युक्ते तद् व्यर्थं सार् तेन किं वा तदनन्तरम् अहं ऋणं स्वीकृत्य एव मम कर्म साधितवान् इति वदति अवगच्छसि वा भस्मनि हुतं मया दत्तं रूप्यकं तत् किं सम्यक् सफलं कृतं वा सा तद्व्यर्थं सार् तेन किमपि न कर्तुं शक्यते कथमस्ति भस्मनि यदा तावत् अग्नौ होमं कुर्मः तदानीम् अग्निः ज्वलति यदि भस्मनि होमं कुर्मः तर्हि किं ज्वलति भस्म विद्यते सर्वं तावत् शान्तं विद्यते सर्वोपि अग्निः शान्तः केवलम् उपरि भस्म एव विद्यते उपरि न अन्तः अपि भस्म एव विद्यते तदानीं होमं करोति तद् हुतं नाम होमः तद्व्यर्थमेव किल सर्वं भस्मनि हुतं प्रवाहे मूत्रितम् अवगतम् उदके विशीर्णं तत् उदके विशीर्णं
जले तावत् प्रक्षिप्तं सार् हिङ्गु विद्यते किल हिङ्गु इदानीं कश्चन वदति यदा पाकं कुर्मः क्वथितम् इत्युक्ते कोळम्बु इति वदन्ति सारः इति रसं वदन्ति तत् तावत् किं तत्र आस्वादं स्वादुकर्तुं तत् स्वादुकर्तुं वयं किं कुर्मः हिङ्गु योजयामः हिङ्गु इति जानासि वा हिङ्गु पेरुङ्गायं योजयन्ति कश्चन चिन्तितवान् तर्हि हिङ्गु योजनेन सर्वं किं स्वादु भवति अतः अहं किं करोमि LG हिङ्गु स्वीकृत्य 1 किलो परिमितं LG हिङ्गु स्वीकृत्य समुद्रे तावत् अहं योजयामि किं तेन समुद्रस्य स्वादुत्वम् अन्यथा भवति वा नैव भवति तत् कथं जातं व्यर्थं जातं कथम् उदके विशीर्णं जले यथा वा किञ्चित् वस्तु विशीर्यते तेन तद् वस्तु तावत् विशीर्णम् इतस्ततः गच्छति एकत्र न तिष्ठति अस्माभिः तत्र निक्षिप्तम् इत्यपि कोऽपि न अवगन्तुं पारयति इतस्ततः गच्छेत् सः तद्वत् सर्वं व्यर्थं जातम् इति एतादृश निष्फलं जातम् इति यदा वक्तव्यं तदानीम् एते प्रयोगाः भवन्ति उदके विशीर्णं भस्मनिहुतं प्रवाहे मूत्रितम् एतैः शब्दैः किम् उच्यते इत्युक्ते क्षेपः उच्यते क्षेपः नाम कः निन्दा क्रियते इदानीं पश्य सूत्रं पश्य सूत्रकारः किं वदति अय् किञ्चित् सप्तम्यन्तं पदं विद्यते वा तत्पदम् इक्तप्रत्ययान्तेन समासं भजते तत्पुरुषसमासः भवति कदा तेन समस्तपदेन यदा निन्दारूपस्य अर्थस्य बोधः प्रतीतिः भवति तदानीमेव पश्य उदके एतत् कथमस्ति सप्तम्यन्तं विद्यते विशीर्णं तत्तावत् इक्तप्रत्ययान्तं विशीर्णमिति उभयोः समासः तत्पुरुषसमासः उदके विशीर्णं निष्फलं निन्दा प्रवाहे मूत्रितं प्रवाहे कथमस्ति सप्तम्यन्तं मूत्रितं कथमस्ति इक्तप्रत्ययान्तम् उभयोः समासः तत्पुरुषः मूत्रे प्रवाहे मूत्रितं कः अर्थः कः अभिप्रायः निन्दा भस्मनि हुतं भस्मनि किं सप्तम्यन्तं हुतं तान्तं न केवलं तान्तं तप्रकृत्यादिकतान्तं किं वक्तव्यं एतेषु उदाहरणेषु पश्य उदके विशीर्णं तदपि त्यज प्रवाहे मूत्रितम् इत्यत्र इक्तप्रत्ययः मूत्रप्रातिपदिकादेव आगतः भस्मनि हुतम् इत्यत्र इक्तप्रत्ययः हूधातोः विहितः एवञ्च मूत्रितं हुतम् एतदुभयं कथमस्ति इत्युक्ते न केवलं तान्तं तत्प्रकृत्यादिकतान्तं विद्यते सूत्रं कथं सूत्रमस्ति इत्युक्ते क्षेपे कथमस्ति क्षेपे इति अस्ति तत्र पूर्वं तावत् तेन अहोरात्रावयवाः किं सूत्रं तेन अहोरात्रावयवाः ततः पूर्वं किमस्ति सप्तमी शौण्डैः किञ्चित् शृणु सप्तमी शौण्डैः इति एकं सूत्रं तस्मात् सूत्रात् सप्तमी इति अनुवर्तते तेन अहोरात्रावयवाः इति सूत्रेण इति सूत्रात् तेन इति अनुवर्तते अत्र सूत्रे क्षेपे इति अनुवर्तते त्रयाणां मेलनेन अयमर्थः भवति सप्तमी इत्युक्ते सप्तम्यन्तं पदं सप्तमी इति एकः प्रत्ययः विभक्तिप्रत्ययस्य कस्यचित् विभक्तिप्रत्ययस्य सप्तमी इति नाम तर्हि प्रत्ययग्रहणे यस्मात् सः विहितः तदादेः तदन्तस्य ग्रहणं तर्हि सप्तमी इति शब्दस्य अयमर्थः सप्तमी प्रकृत्यादिकसप्तम्यन्तं सप्तमी प्रकृत्यादिकसप्तम्यन्तम् इक्तेन इति विद्यते सोऽपि प्रत्ययः एवञ्च तप्रकृत्यादिकतप्रत्ययान्तेन सप्तमी प्रकृत्यादिकसप्तमी प्रत्ययान्तं तप्रकृत्यादिकतप्रत्ययान्तेन समस्यते तस्य समासस्य तत्पुरुषः इति नाम भवति कदा अयं समासः क्षेपे अवगतं वा
एवञ्च कानि उदाहरणानि प्रधान उदाहरणानि भस्मनिहुतं प्रवाहे मूत्रितम् इति एतदुभयं स्वीकुरु। इदानीम् अस्माकं तावत् अन्यः लोके प्रयोगः विद्यते। आचार्यः शिष्यं दृष्ट्वा गौरवसदृशं शिष्यं दृष्ट्वा किमर्थं सदा आगच्छसि सर् गन्तव्यं सर् तत्र गन्तव्यं सर् अत्र गन्तव्यं सर् तेनालीं प्रति गन्तव्यं सर् महानगरं प्रति गन्तव्यं सर् इति अतीव त्वरा विद्यते तव। कदापि किञ्चित् कालपर्यन्तं न तिष्ठसि। अत्र गन्तव्यम् इति इतस्ततः कदा इतस्ततः सदा भ्रमन्येव असि इति तावत् निन्दति। तदर्थं किं वदति, कीदृशशब्दं प्रयुङ्क्ते, तव एतत् चरित्रम् अवतप्ते नकुलस्थितं विद्यते इत्युक्ते तप्तप्रदेशः विद्यते। नकुलः स्वतः एव कदाचित् एकत्र न तिष्ठति, इतस्ततः सः भ्रमति। किञ्च तदपि क्षेत्रं यदि अवतप्तं भवति तदानीम् अत्यन्तम् इतस्ततः गच्छेत्। यथा वा तादृशनकुलः तादृशप्रदेशे क्षणमपि तूष्णीं न तिष्ठति, तदा त्वमपि क्षणं तूष्णीं न तिष्ठसि, सदा किमपि कुरुषे। तव एतत् अवतप्ते नकुलस्थितम् इति प्रयुङ्क्ते। अवतप्ते नकुलस्थितिशब्दस्य क्षेपः इति अर्थः, निन्दा इति अर्थः। इदानीं तत्र अनेन सूत्रेण तत्र समासः भवति वा इति अस्माकं संशयः जातः। किं कारणम्? अवतप्ते इति सप्तम्यन्तं तद् अङ्गीकरोमि। नकुलस्थितं विद्यते किल, तत्र स्थितं नकुल इति प्रथमं विद्यते, तदनन्तरं स्था विद्यते, तदनन्तरम् इक्तप्रत्ययः विद्यते। तत्र इक्तप्रत्ययप्रकृत्यादिक इक्तप्रत्ययान्तेन इत्युक्ते स्थितम् एव तप्रकृत्यादिकक्तान्तं नकुलशब्देन सह यदि योजयामः इत्युक्ते अवतप्ते स्थितम् इति भवति। मूत्रे उदके विषि तदपि मास्तु, प्रवाहे मूत्रितं तद्भवति, भस्मनिहुतं तद्भवति। इदानीं तप्रकृत्यादिकक्तान्तम् इति यत् स्वीकुर्मः तत्र पूर्वत्र कश्चन शब्दः विद्यते। तर्हि तेन सह यदि स्वीकुर्मः सः तप्रकृत्यादिकक्तान्तः न भवितुमर्हति। प्रकृते अवतप्ते स्थितम् इति साधु, अवतप्ते नकुलस्थितम् इति नकुलस्थितिशब्देन सह अस्य कस्य अवतप्ते इति शब्दस्य समासः न भवति किल। एतत् सूत्रं विद्यते, सा परिभाषा विद्यते, तां परिभाषां यदि प्रकृते सञ्चारयामः तर्हि समासः न भवति। परन्तु अस्माकं रूपम् इष्टं, किं कर्तव्यम् इति प्रश्नः। तदानीं किञ्चित् अन्यां परिभाषाम् आरभते। कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणं। सः वदति, भोः वस्तुतः मया सामान्यविधिः उक्तः। इत्युक्ते सर्वस्यापि प्रत्ययस्य विषये यत्र यत्र प्रत्ययः गृह्यते सः सर्वोपि तत्र सर्वत्र प्रत्ययप्रकृत्यादिक तत्प्रत्ययान्तं ग्राह्यम्। अयं सामान्यविधिः। परन्तु प्रत्ययाः बहुविधाः सन्ति। कृत्प्रत्ययाः, तद्धितप्रत्ययाः, तद्वत् विकरणप्रत्ययाः, तिङ्प्रत्ययाः, सुप्रत्ययाः बहवः सन्ति। तेषां प्रत्ययानां मध्ये कृत्प्रत्ययविषये कश्चन विशेषः विद्यते। कृत्प्रत्ययविषये तदादि इति अंशस्य कदाचित् त्यागं कर्तुं शक्नुमः। अवगतं वा? इत्युक्ते प्रकृते इक्तप्रत्ययः कृत् प्रत्ययः, कृत् प्रत्ययविषये कृत् प्रकृत्यादिक कृत् प्रत्ययान्त इत्येव अर्थः स्वीकर्तव्यः इति न पश्य। तत्र स च कृत् प्रकृत्यादिक कृत् प्रत्ययान्तः गतिपूर्वः अपि भवितुमर्हति, कारकपूर्वः अपि भवितुमर्हति। अवगच्छसि वा? कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम्। एवञ्च तादृशशब्दस्य आदौ यदि गतिसंज्ञकः कश्चन शब्दः भवेत् तेन दोषः नास्ति। आदौ यदि किञ्चित् कारकं भवेत्, कारकशब्दः, कारकवाचकः, कारकविशेषवाचकः यदि भवेत् तदानीं क्लेशः नास्ति इति। ओ एवं वा? तर्हि पश्य, गतिकृद्ग्रहणे गतिकारकपूर्वस्य अपि ग्रहणं, गतिकारकरहितस्य अपि ग्रहणं।
तत्र भस्मनि हुतम् इत्यत्र भस्मनि इति सप्तम्यन्तं हुतम् इति केवलतप्रकृत्यादिक्तान्तं तत्र पूर्वत्र गतिः अपि नास्ति कारकमपि नास्ति प्रवाहे मूत्रितम् इत्यत्रापि मूत्रितशब्दात् प्राक् कारकमपि नास्ति गतिः अपि नास्ति प्रकृते अवतप्ते नकुलस्थितं तत्र नकुलस्थितशब्दस्य प्रथमम् एवं विग्रहः कर्तव्यः नकुलस्य स्थितं नकुलस्थितं कथं तत्र नकुलस्य इति का विभक्तिः षष्ठी परन्तु अर्थः तावत् कर्तरि षष्ठी षष्ठ्याः कः अर्थः कर्ता अर्थः अवगतं पश्य तत्र स्थितिक्रिया विद्यते किल स्थितिक्रियायां नकुलः कथमस्ति कर्ता अस्ति एवञ्च नकुलस्थितशब्दः कीदृशः अस्ति कारकपूर्वः अस्ति एवञ्च इदानीं पश्य क्षेपे सप्तमी प्रकृत्यादिकसप्तम्यन्तं क्तप्रकृत्यादिकक्तप्रत्ययान्तेन केवलक्तप्रकृत्यादिकक्तप्रत्ययान्तेन गतिपूर्वकक्तप्रकृत्यादिकक्तप्रत्ययान्तेन अथवा कारकपूर्वकक्तप्रकृत्यादिकक्तप्रत्ययान्तेन समस्यते इति त्रयः अर्थाः एवञ्च प्रवाहे मूत्रितं भस्मनि हुतं तदुभयं कथम् अस्ति शुद्धमस्ति अवतप्ते नकुलस्थितम् इति तत् कथमस्ति कारकपूर्वमस्ति तत् कथमस्ति कारकपूर्वमस्ति उदके विशीर्णमिति वदामः किल तत्र वि इति गतिः शीर्णम् इति तत्तावत् तप्रकृत्यादिकतान्तं केवलं शीर्णं तत्र वि इति यदि योजयामः तर्हि वि इति गतिः गतिपूर्वकतप्रकृत्यादिकतान्तेन स एवञ्च एतादृशकृद्विषये तावत् एवं त्रयः अर्थाः सम्भवन्ति एवञ्च अवतप्ते नकुलस्थितम् उदके विशीर्णम् इत्यादि प्रयोगानाम् उपपत्तये इयं परिभाषा स्वीकृता कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् उपरि पठ कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् अस्याश्च कर्मणि तान्ते उत्तरपदे अनन्तरः गतिः प्रकृतिस्वर इत्यर्थके गतिरनन्तरः इति सूत्रे अनन्तरग्रहणं ज्ञापकम् अस्याः परिभाषायाः ज्ञापकं किम् इयं तावत् प्राचीनपरिभाषा इयं तावत् अस्माकं व्याकरणशास्त्रे स्वीकर्तुं शक्यते इत्यत्र किमपि गमकं विद्यते वा अस्ति गतिरनन्तरः इति सूत्रे किम् अनन्तरग्रहणमेव अस्याः परिभाषायाः ज्ञापकं तत् कथं ज्ञापकं भवति इति अनन्तरं पाठयामि यतः स्वरविषये बहु पाठनीयं विद्यते तत्सर्वं पाठयित्वा अनन्तरम् एतत् पाठयामि तदनन्तरं तद्धि अभ्युद्धृतम् इत्यादौ अतिव्याप्तिवारणार्थं प्रत्ययग्रहणपरिभाषया उद्धृतशब्दस्य तान्तत्वाभावादेव अप्राप्तौ तद्व्यर्थं सदस्यान् ज्ञापकम् उपरि न च अभ्युद्धृतम् इत्यादौ परत्वात् गतिर्गतौ इत्यनेन इत्यनेन अभेः निर्घातः एव इति वाच्यम् आदादिस्थत्वेन पदार्थपरत्वाभावेन च तदप्राप्तेः अनन्तरग्रहणे कृते तु तत्सामर्थ्यात् गत्याक्षिप्तधातु निरूपितम् अयं सर्वोपि तद्विषयकः एव उपरि विद्यते इति न दोषः न च अभ्युद्धृतम् इत्यादौ अभिना समासे अनन्तरस्योदः पूर्वपदत्वाभावेपि स्वरार्थं तदिति वाच्यम् कारकात् दत्त इति सूत्रे कारकात् इति योगं विभज्य गतिग्रहणम् अनुवर्त्य कारकारेव परं गतिपूर्वपदं तान्तम् अन्तोदात्तम् इति नियमेन स्थाथादिस्वराप्राप्त्या कृत्स्वरेण उदात्तत्वं सः सर्वोपि तद्विषयकः उपरि तस्मात् अनन्तरग्रहणं निवृत्त्यर्थमेव इति ज्ञातम् उपरि कृद्ग्रहण इति च परिभाषाभ्यां कृदन्तेन समासे कृते विशिष्टादेवानि सिद्ध्यते न तु संकौटिनम् इति
पुंयोगात् सूत्रे भाष्ये उक्तम् अन्यथा तत्र केवलं इत्यस्य अपि अनुबन्धत्वात् तथा अणि पाक्षिकदोषो दुर्वारः एव स्यात् स्पष्टं चेदं सर्वं समासे अणिं पूर्वे इति सूत्रे भाष्यक्रियतयोः मदिरनन्तरः इत्यत्र तु गतेः पूर्वपदस्य क्रान्त उत्तरपदे परे कार्यविधानात् तत्समाधानेऽपि केवलस्य क्रान्तत्वेन ग्रहणं गोत्रम् इयञ्च कृत्सामान्यग्रहणे कृद्विशेषग्रहणे च न तु कृतकृद्ग्रहणे इति अनुपसर्जनात् इति सूत्रे भाष्ये तत् पाठयामि इदानीम् एतदपि पूर्वं किञ्चित् उदाहृतवान् किञ्चित् इदानीं पश्य इयं परिभाषा कीदृशसन्दर्भेषु कीदृशविषयेषु प्रवर्तते इति उच्यते किमुक्तं कृद्ग्रहणे यत्र यत्र कृद्ग्रहणं भवति तत्र सर्वत्र इयं परिभाषा प्रवर्तते इति कृद्ग्रहणं च मां पश्य वस्तुतः कृद्ग्रहणं त्रिभिः प्रकारैः भवति अहं किञ्चित् उदाहरामि रामानुजः अस्ति सः छात्रः सः मनुष्यः अपि रामानुजस्य निर्देशः त्रिभिः प्रकारैः भवितुमर्हति कथं हे मनुष्य इत्यपि रामानुजस्य निर्देशः हे छात्र इत्यपि निर्देशः भवितुमर्हति हे रामानुज इत्यपि निर्देशः भवितुमर्हति तत्र रामानुज इत्यपि मास्तु हे हे तृतीयवर्षीयवैयाकरण हे तृतीयवर्षीयवैयाकरण इत्यपि निर्देशः तत्र प्रथमनिर्देशः विद्यते किल प्रथमनिर्देशः सः मनुष्यसामान्यपरः इत्युक्ते छात्रभिन्न उभयपरः विद्यते यद्यपि छात्र तद्भिन्न उभयपरः सः प्रयोगः कः हे मनुष्य इति तथापि प्रकृते कः निर्दिश्यते रामानुजः प्रकृति इदानीं कथमस्ति छात्रः अस्ति एवञ्च छात्रस्य रामानुजस्य निर्देशः मनुष्य इति शब्देन कीदृशशब्देन छात्र तद्भिन्न उभयसाधारणीभूतेन शब्देन छात्रस्य निर्देशः भवितुमर्हति एकः प्रयोगः छात्रस्य निर्देशः छात्रसामान्यशब्देन अपि भवितुमर्हति हे छात्र इत्यत्र छात्रशब्दः छात्रसामान्यपरः इत्युक्ते तृतीयवर्षीयवैयाकरणमपि सः शब्दः बोधयेत् प्रथमवर्षीयवैयाकरणमपि सः बोधयेत् अवैयाकरणमपि बोधयेत् सः यः व्याकरणं छात्रशब्दः सर्वपरः एव एवञ्च तत्र छात्र अत्र आगच्छ इत्युक्ते अयं वैयाकरण तद्भिन्न उभयपरः हे तृतीयवर्षीयवैयाकरण इत्युक्ते तत्र छात्रविशेषपरः परन्तु प्रकृते त्रिभिः अपि प्रकारैः कः निर्दिश्यते रामानुजः एव निर्दिश्यते एवमेव शास्त्रे अपि भवितुमर्हति पश्य इक्तप्रत्ययः विद्यते इक्तप्रत्ययस्य त्रिभिः प्रकारैः निर्देशः भवति इक्त इत्युक्ते केवलम् इक्तप्रत्ययः एव ग्रहीतुं शक्यते अयं च निर्देशः कृत्विशेषनिर्देशः कथं कृत् सामान्यनिर्देशः कृत् सप्तं यन्तं कृता सह समस्यते इत्युक्ते सः निर्देशः सामान्यनिर्देशः सप्तं यन्तः प्रत्ययेन सह समस्यते इत्युक्ते सः कृत् कृत् भिन्न इति उभयपरः एवञ्च त्रिभिः प्रकारैः बहवः अन्येपि प्रकाराः भवितुमर्हन्ति इदानीम् एतान् प्रकारान् स्वीकुर्वन्तु इयं परिभाषा विद्यते किल कृद्ग्रहणे इयं परिभाषा प्रवर्तते कीदृशकृद्ग्रहणे इति न उक्तं यः निर्देशः कृत् कृत् भिन्न उभयपरः इत्युक्ते प्रत्ययसामान्यपरः तादृशस्थलेपि इयं अवगच्छसि वा सूत्रं कथमस्ति इत्युक्ते सप्तं यन्तं प्रत्ययेन सह समस्यते इति विद्यते प्रत्ययः सर्वोपि गृहीतुं शक्यते प्रकृते कृत्प्रत्ययः गृह्यते
एवञ्च तादृशस्थले यद्यपि मनुष्यशब्देन सर्वोपि गृहीतुं शक्यते, छात्रशब्देन सर्वोपि गृहीतुं शक्यते, तथापि प्रकृते मनुष्यशब्देन छात्रशब्देन च रामानुजः गृह्यते इति कृत्वा मम सन्तोषः विद्यते। भवितुमर्हति वा न वा? तद्वत् यत्र सामान्यनिर्देशन प्रत्ययसामान्यनिर्देशेन कृत् गृह्यते तत्रापि इयं परिभाषा प्रवर्तते। कृत् सामान्यनिर्देशे कृतेपि इयं परिभाषा प्रवर्तते, कृत् विशेषनिर्देशेपि इयं परिभाषा प्रवर्तते इति स्वीकर्तुं शक्नुमः वा इति प्रश्नः। तदानीं वदति एवं न, यः निर्देशः प्रत्ययसामान्यपरः विद्यते तादृशस्थले इयं परिभाषा न प्रवर्तते। किं कारणं? सूत्रं कथमस्ति? कृद्ग्रहणे इति विद्यते, प्रत्ययग्रहणे इति सूत्रं नास्ति। अतः यः निर्देशः कृत् विशेष कृत् सामान्यपरः विद्यते तत्र इयं परिभाषा प्रवर्तते। कृद् अकृत् प्रत्ययसामान्यविषये इयं परिभाषा न प्रवर्तते। पुनः एकवारं पठ। तत्सर्वं तावत् ज्ञापकविषयकं। तदा इयं परिभाषा कृत् सामान्यग्रहणे कृत् विशेषग्रहणे च इयं परिभाषा इत्युक्ते कृतकृत् प्रतिग्रहणेन। एवञ्च यदि कुत्रापि सूत्रे कृत् इति निर्दिश्यते तत्र तावत् कृत् प्रकृत्या गतिपूर्वक कृत् प्रकृत्यादिककृदन्तः, कारकपूर्वक कृत् प्रकृत्यादिककृदन्तः, केवल कृत् प्रकृत्यादिककृदन्तः इति त्रिधा अर्थं कर्तुं शक्नुमः। प्रत्ययेन इति निर्दिष्टे तत्र तावत् प्रत्ययप्रकृत्यादिकप्रत्ययान्तेन इत्येव अर्थः स्वीकर्तव्यः। गतिपूर्वक कारपूर्वक प्रत्ययप्रकृत्यादिकप्रत्ययान्तेन च न स्वीकर्तव्यः। अवगच्छसि वा? भवतु समाप्तम्। उपरि उपरि अवतारिका नास्ति। पदाङ्गाधिकारे तस्य च तदन्तस्य च। इदानीं पदाधिकारः इति कश्चन अधिकारः। अधिकारः इत्युक्ते प्रकरणम् इति स्वीकुरु। एकः भागः, एकं प्रकरणम्, एकं पोर्षन् इत्युक्ते पदस्य इति पदं तत् यत्र यत्र अनुवर्तते तत्सर्वं अधिकारः नाम अनुवृत्तिः। अङ्गाधिकारः नाम अङ्गस्य इति एकं पदम्, एकं सूत्रं तत् यावत्पर्यन्तम् इत्युक्ते पञ्चसु पादेषु अनुवर्तते, पञ्चपादपर्यन्तम् अङ्गस्य इति। एवञ्च तावतः भागस्य किं नाम अङ्गाधिकारः। अनयोः अधिकारयोः पदाधिकारे अङ्गाधिकारे च तस्य च तदन्तस्य च यः निर्दिष्टः सोऽपि ग्राह्यः तदन्तोऽपि ग्राह्यः। पदाङ्गाधिकारे तस्य च तदन्तस्य च ग्रहणम्। अवगतं वा? इदानीं डिक्षनरीं पठामः, तत् पठनात् पूर्वं तावत् अब्रीवेशन्स् इति लिखन्ति। अत्र कथं वा अस्य कोशस्य पठनं कर्तव्यं, साङ्केतिकपदानां कः अर्थः इति निर्दिशन्ति किल, तद्वत् सूत्राणि कथं पठनीयानि इति अब्रिवेशन् रूपेण एताः परिभाषाः सन्ति। पदम् अङ्गं च इदानीं पदस्य इति विद्यते, अङ्गस्य इति विद्यते। तस्मिन् अधिकारे पदस्य इति विशेष्यं भवति, अङ्गस्य इति विशेष्यं भवति। विशेषणं किं? यदि किञ्चित् विशेष्यं तर्हि विशेषणं स्यात् किल। इदानीम् अयं घटः विशेष्यं विशेषरूपेण अस्ति इत्युक्ते किं विशेषणम् इति पृच्छति। इदानीं श्वेतवर्णः घटः, कृष्णवर्णः घटः इत्युक्ते श्वेतवर्णः कृष्णवर्णः इति एतत् सर्वं किं भवति? विशेषणपदं, विशेषणसमर्पकं पदं भवति। एवमेव किल। तद्वत् प्रकृते अङ्गस्य इति अधिकारः, पदस्य इति अधिकारः, भिन्नभिन्न अधिकारः। तत्र तेषु सूत्रेषु यानि
इतराणि पदानि सन्ति तानि सर्वाण्यपि पदस्य इत्येतत् प्रति विशेषणानि अङ्गस्य इत्येतत् प्रति विशेषणानि तावत्पर्यन्तम् एवञ्च सर्वेषु अधिकारपूर्तिपर्यन्तं विशेष्यम् एकमेव विशेषणं भिन्नभिन्नं भवति किं भवति तत्तत् सूत्रानुरोधेन भवति किमर्थम् एतदुच्यते इत्युक्ते येन विधिस्तदन्तस्य इति एकं सूत्रं नैव पठितं स्यात् इति चिन्तये युवभ्याम् नैव पठितं भवतु इत्युक्ते व्याकरणशास्त्रे एवं नियमः विद्यते यदा किञ्चित् विशेषणं वयं शृणुमः पश्यामः तर्हि विशेषणस्य विशेषणान्तम् इत्यर्थः स्वीकर्तव्यः उदाहरणं पश्य येः अच् इति एकं सूत्रं येः इति पञ्चमी विभक्त्यन्तं येः इत्यस्य इकारात् इत्यर्थः धातोः इति एकं पदम् अनुवर्तते इकारात् धातोः अच् इति भवति तर्हि धातोः इति विशेष्यम् इकारात् इति विशेषणं यदा विशेषणम् अस्ति तर्हि विशेषणान्तम् इत्यपि अर्थं स्वीकुर्याम् एवञ्च इकारात् इत्यस्य इकारान्तात् इत्यपि अर्थः तस्य द्वौ अर्थौ इकारात् धातोः अच् इकारान्तात् धातोः अच् इति द्वौ अर्थौ इकारात् धातोः अच् प्रत्ययः कुत्र इ इति धातुः इन् गतो धातुः इ सः इकारः एव सः धातुः अपि स एव तस्मात् अच् प्रत्ययः इ अच् अच् इति प्रत्याहारः नास्ति अयं प्रत्ययः प्रत्याहारः अन्यः प्रत्ययः अन्यः इ अच् इति विद्यते तत्र चकारस्य इत्संज्ञा लोपः अ इ अ इकारस्य गुणः ये अ एकारस्य अयादेशः अयु अ अयः अयः नाम गमनम् अयनम् इति पश्यामः किल तद्वत् अत्रापि भवति इकारान्तादपि धातोः जि धातुः विद्यते सः इकारः नास्ति इकारान्तः विद्यते चकार इकारौ स्तः तस्मात् अच् प्रत्यये जि अ जे अ जय् अ जयः इति भवति एवञ्च इदं किमर्थम् एतत् पाठितं येन विधिस्तदन्तस्य किमस्ति येन विधिस्तदन्तस्य इत्यस्ति कः अर्थः विशेषणं तदन्तस्य संज्ञा स्यात् स्वस्य च रूपस्य विशेषणेन स्वान्तं ग्राह्यम् इति एकः नियमः तर्हि पदाधिकारः अङ्गाधिकारः विद्यते पदस्य अङ्गस्य इति तदुभयं तत्र तत्र विशेष्यं विशेषणं किम् इति प्रश्नः कृतः तत्र तत्र सूत्रे यानि यानि पदानि सन्ति तान्येव विशेषणानि एवञ्च विशेषणं तत्तद् विशेषणमादाय विशेषणान्तं पदं विशेषणान्तम् अङ्गम् इत्येवम् अर्थः स्वीकर्तव्यः उपरि पठ एवञ्च तदनन्तरं पृच्छति किमर्थम् इयं परिभाषा येन विधिस्तदन्तस्य इति सूत्रं विद्यते किल इदानीं पश्य पदस्य इति विशेष्यं विद्यते तस्मिन् सूत्रे विशेषणपदानि भवेयुः एवञ्च येन विधिः सूत्रस्य सञ्चारेण विशेषणान्तस्य तादृशविशेषणान्तस्य अङ्गस्य विशेषणान्तस्य पदस्य इति अर्थः सिद्ध्यति तर्हि इयं परिभाषा किमर्था इति चेत् तदानीं सत्यं त्वया यः प्रश्नः कृतः सः समीचीनः तस्य सूत्रस्य एव विस्तारः इयं परिभाषा येन विधिस्तदन्तस्य इति सूत्रस्य अयं प्रपञ्चः नाम विस्तारः चिततूलभारिषु वा संख्या का कः षष्ठाध्यायः पादः तृतीयः पादः रामानुज किञ्चित् वद तृतीयपादे पञ्चषष्टितमं सूत्रं पश्य इष्टकेशीकामालानां
चिततूलभारिषु इति विद्यते। इष्टका इषिका माला त्रयः शब्दाः निर्दिष्टाः। इष्टका इषिका मालानां चिततूलभारिषु चिततूलभारी इति त्रयः निर्दिष्टाः। इष्टकेषिका मालानाम् इति षष्ठी बहुवचनं, चिततूलभारिषु इति सप्तमी बहुवचनं। एवञ्च उद्देश्यमपि निर्दिष्टं निमित्तमपि निर्दिष्टं। कः विधीयते? ह्रस्वः विधीयते। कस्य ह्रस्वः? उद्देश्यस्य ह्रस्वः। उद्देश्यस्य कस्य भवति? उद्देश्यस्य अन्त्यस्य भवति। अलोन्त्यस्य किम्? अलोन्त्यस्य उद्देश्यस्य अन्त्यस्य भवति। इदानीं यथासङ्ख्यम् अनुदेशः समानाम्। इदानीं संख्या तावत् समा विद्यते। एवञ्च प्रथमेन सह अन्वयः, द्वितीयस्य द्वितीयेन इत्येवम्। इष्टका शब्दात् चितशब्दे परे इष्टका इत्यस्य ह्रस्वः। इषिका शब्दात् तूलशब्दे परे इषिका शब्दस्य ह्रस्वः। माला शब्दात् भारी शब्दे परे माला शब्दस्य ह्रस्वः। कथम्? इष्टका चितम् इष्टकचितम्, इषिका तूलम् इषिकतूलम्, माला भारी कन्या मालभारिणी कन्या। प्रयोगः जातः। अवगतं? व्याकरणशास्त्रे यत् निर्दिष्टं तदेव स्वीकर्तव्यं। प्रकृते एकं शब्दं स्वीकुर्मः, इष्टका शब्दः तद्वत् चितशब्दः। सूत्रे इष्टका शब्दः एव निर्दिष्टः, तर्हि इष्टका शब्दस्य एव वस्तुतः ह्रस्वः भवितुमर्हति। परन्तु अस्माकं प्रयोगे कः इष्टः इत्युक्ते पक्वेष्टकचितं। किं? न केवलम् इष्टका, पक्वशब्दोपि विद्यते पक्वेष्टका इति। तत्रापि अस्माकं ह्रस्वः स्यात्। तदर्थं किं कर्तव्यम् इति प्रश्नः। तदानीं सर् आगच्छन्तु सर्। जातं वा? नो, तत्र तावत् समयः विलम्बेन गच्छति। तत्र प्रातः गत्वा पुनरागतः। इदानीम् इष्टका शब्दात् चितशब्दे परे ह्रस्वे कृते इष्टकचितम् इति जातं। पक्वेष्टका विद्यते। पक्वेष्टका शब्दात् चितशब्दे परे ह्रस्वः भवति वा इति संशयः। वस्तुतः किमुक्तं? वस्तुतः यत् निर्दिष्टं तदेव ग्राह्यम्। इदानीं किं विद्यते इत्युक्ते अत्र पदस्य इति अनुवर्तते। किम् अनुवर्तते? पदस्य। पश्य इष्टकायाः पदस्य। तर्हि पदस्य इति विशेष्यम् इष्टका इति विशेषणं जातं। तदानीम् इष्टकान्तमपि गृहीतुं शक्यते। एवञ्च इष्टकायाः पदस्य अथवा इष्टकान्तस्य पदस्य उभयोः अपि ह्रस्वः भवति चितशब्दे परे। तेन पक्वेष्टका इत्यत्रापि ह्रस्वः पक्वेष्टकचितः, इष्टका शब्दस्यापि ह्रस्वः इष्टकचितः। एवं कथं वस्तुतः यदि केवलं सूत्रं पठामः एतत् न सिद्ध्यति। कास्ति परिभाषा? पदाङ्गाधिकारे तस्य च तदन्तस्य च यः निर्दिष्टः सोऽपि ग्राह्यः तदन्तमपि ग्राह्यमिति उक्तत्वात् सर्वत्र पक्वेष्टकचितं इषिकतूलं मुञ्जेशीकतूलं तदुभयं भवति। तदनन्तरं मालभारिणी तद्वत् किं कुन्दमालभारिणी तदपि भवति। एवञ्च रूपद्वयं सिद्ध्यति। अतः इयं परिभाषा पदाङ्गाधिकारे तस्य च तदन्तस्य च इति आवश्यकं। समाप्तं वा? समापयामि।